राम राम राम। सर्वेभ्यः नमस्काराः। अष्टाध्यायीकक्षार्थं स्वागतम्। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. So today we will first do the teaching and then do the practice session. विहानस्ति वा? अमण्णा अस्मि। अथ तृतीयाध्याये चतुर्थः पादः। अथ तृतीयाध्याये चतुर्थः पादः। अथ तृतीयाध्याये चतुर्थः पादः। एकषष्टितमं सूत्रम् स्वाङ्गे तस्प्रत्यये कृद्भोः स्वाङ्गे तस्प्रत्यये कृभ्वोः। स्वाङ्गे तस्प्रत्यये कृभ्वोः। नाधार्थप्रत्यये च्व्यर्थे नादार्थप्रत्यये च्व्यर्थे। नादार्थप्रत्यये च्व्यर्थे। तूष्णीमि भुवः तूष्णीमि भुवः। तूष्णीमि भुवः। अन्वच्यानुलोम्ये अन्वच्यानुलोम्ये। अन्वच्यानुलोम्ये। शकधृषज्ञाग्लाघटरफलभक्रमसहार्हास्त्यर्थेषु तुमुन् शकधृषज्ञाग्लाघटरफलभक्रम सहार्हास्त्यर्थेषु तुमुन्। शकधृषज्ञाग्लाघटरफलभक्रम सहार्हास्त्यर्थेषु तुमुन्। पर्याप्तिवचनेष्वलमर्थेषु पर्याप्तिवचनेष्वलमर्थेषु। पर्याप्तिवचनेष्वलमर्थेषु। कर्तरिकृत् कर्तरिकृत्। कर्तरिकृत्। भव्यगेयप्रवचनीयोपस्थानीयजन्याप्लाव्यापात्या वा भव्यगेयप्रवचनीयोपस्थानीयजन्याप्लव्यापात्या वा। भव्यगेयप्रवचनीयोपस्थानीयजन्याप्लव्यापात्या वा। लः कर्मणि च भावे च कर्मकेभ्यः लः कर्मणि च भावे च कर्मकेभ्यः। लः कर्मणि च भावे च कर्मकेभ्यः। तयोरेव कृत्यक्तखलर्था तयोरेव कृत्यक्तखलर्थाः। तयोरेव कृत्यक्तखलर्थाः। आदिकर्मणिक्तः कर्तरि च आदिकर्मणिक्तः कर्तरि च। आदिकर्मणिक्तः कर्तरि च। गत्यर्था कर्म कश्लिशशींस्था सा सवसजनरुहजीत्यतिभ्यश्च गत्यर्था कर्म कश्लिषशींस्था सवसजनरुह जीर्यतिभ्यश्च। गत्यर्था कर्म कश्लिषशींस्था सवसजनरुह जीर्यतिभ्यश्च। दाशगोघ्नौ सम्प्रदाने दाशगोघ्नौ सम्प्रदाने। दाशगोघ्नौ सम्प्रदाने। भीमादयोपादाने भीमादयोपादाने। भीमादयोपादाने। ताभ्यामन्यत्रोणादयः ताभ्यामन्यत्रोणादयः। ताभ्यामन्यत्रोणादयः। क्तोऽधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः क्तोऽधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः। क्तोऽधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः। लस्य लस्य
लस्य तिप्तश्चिसिप्तस्थमिवस्मस्ताताञ्झथा साथान् त्वमित्वहि महिम् तिप्तस्झिसिप्तस्थमिवस्मस्ताताञ्झथा साथान् त्वमित्वहिमहि तिप्तस्झिसिप्तस्थमिवस्मस्ताताञ्झथा साथाद्वमित्वहिमहि इत आत्मनेपदानान्तेरे इत आत्मनेपदानान्तेरे इत आत्मनेपदानान्तेरे थासस्से थासस्से लिटस्तझयोरे शिरे लिटस्तझयोरे शिरेत् परस्मैपदानान्नलतु सुस्थलतु सणन्वमाः परस्मैपदानां नलतु सुस्थलतु सणल्वमाः परस्मैपदानां नलतु सुस्थलतु सणल्वमाः विदोलटो वा विदोलटो वा ब्रुवः पञ्चानामादित आहो ब्रुवः ब्रुवः पञ्चानामादित आहो ब्रुवः पञ्चानामादित आहो ब्रुवः लोटो लङ्वत् लोटो लङ्वत् एरुः एरुः सेर्ह्यपिच्च वाच्छन्दसि वाच्छन्दसि मेर्निः मेर्निः आमेतः आमेतः सवाभ्यां वामौ सवाभ्यां वामौ आडुत्तमस्य पिच्च आडुत्तमस्य पिच्च एत ऐ लेटो डाटौ लेटो डाटौ आत ऐ वैतोऽन्यत्र वैतोऽन्यत्र इतश्च लोपः परस्मैपदेषु इतस्तलोपः परस्मैपदेषु स उत्तमस्य नित्यं नित्यं इतश्च तस्थस्थमिपान्तान्तन्तामः तस्थस्थमिपां लिङः लिङः यासुट्परस्मैपदेषूदात्तो ङिच्च यासुट्परस्मैपदेषूदात्तो ङिच्च चिदाशिषि चिदाशिषि झस्यरन् इटोत् इटोत् सुट्तिथोः सुट्तिथोः झेर्जुस् सिजभ्यस्तविदिभ्यश्च सितभ्यस्तविदिभ्यश्च आतः लङः शाकटायनस्यैव द्विषश्च तिंशित् सार्वधातुकम् आर्धधातुकं शेषः लिट् लिट् च ङिङाशिषि
लिङ्गाशिषि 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 तत्र you shouldn't over stress also. At the same time, you shouldn't tell talavya also. It is लिङ्गाशिषि. लिङ्गाशिषि लिङ्गाशिषि You are trying to overstress that. Try to avoid that. छन्दस्युभयथा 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 धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिटस्तस्थस्थमिपान् सप्तदश धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिटस्तस्थस्थमिपां सप्तदश धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिटस्तस्थस्थमिपां सप्तदश इति पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः सम्यक् Now those who would like to practice kindly raise your hand. So today we will chant Chaturtha Pada. Uma Avadhani Bhagini. राम राम Ramnan. पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः धातुसम्बन्धे प्रत्ययाः क्रियासमभिहारे लोटो हिस्वो वाच तद्ध्वमोः समुच्चयेऽन्यतरस्यां यथा विद्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लङ् लिटः छन्दसि लुङ् लङ् लिटः निगर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे सेनध्यै अध्यैन् कद्यै शद्यै शद्यैन् तवै तवेन् तवेनः प्रयैरोहिष्यै अव्यथिष्यै दृशे विख्येच्च शहि न मुल्कमुलौ ईश्वरेतो सुङ्कसुनौ इत्यार्थे तवैकेन्यत्वनः अवचक्षे च आवलक्षणे स्थेन् क्रियवतिचरि हुतमिजनिभ्यस्तोसुन् सृपितृदोः पुष्कसुन् अलणितयुभोः प्रतिषेधयोः प्राचां त्वा उदीचां माङ्गो व्यतिहारे परावरयोगे च समानकर्तृकयोः पूर्वकाले अभीक्ष्येण मुञ्च न यद्यानाकाङ्क्षे विभाषाग्रे न यद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे त्वयि स्वादुमि नमुल् अन्यथैवङ् कथमित्थंसु सिद्धा प्रयोगश्चेत् यथा तथयोरसूया प्रतिवचने कर्मणि दृशिविदोः साकल्ये यावति विन्दजीवोः चर्मोदरयोः पूरेः वर्षप्रमाण कूलोपश्चास्यान्यतरस्यां चेले क्नोपेः निमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु पिशः समूलाकृतजीवेषु हन्क्रीग्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे कुशः अधिकरणे बन्धः संज्ञायां कर्तोर्जीवपुरुषयोर्नशिवहोः ऊर्ध्वे शुशिपूरोः उपमाने कर्मणि च कषादिषु यथा विद्यनुप्रयोगः उपदंशस्तृतीयायां धन्यवादः. So we'll chant 40 sutras today. Subbarao Mahodaya. Namaskar Mahodaya. Namaskara. From Patya, sir. Yes, Mahodaya. 41. Adhikarane Bandha. 41.
स्वे पुषः अधिकरणे बन्धः संज्ञायां कर्त्रोर् कर्तृर्जीवपुरुषयोर्नशिवहोः ऊर्ध्वे सुषिपूरोः उपमाने कर्मणि च कषादिषु यथा विद्यनुप्रयोगः उपदंशस् उपदंशस्तृतीयायाम् हिंसार्थानां च समानकर्मकाणां सप्तम्यां चोपपीडरुध कर्षः समासक्तौ प्रमाणे च अपादाने परीप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विषिपतिपदिस्कन्दां व्याप्यमाना सेव्यमानयोः अस्यति तृशोक्रियान्तरे कालेषु नाम्न्यादिशि ग्रहोः अव्यये यथाभिप्रथाख्याने क्रियः त्वाण्णमुलौ तिर्यच्यपवर्गे स्वाङ्गे तस्य प्रत्यये कृभ्वोः नाधार्थप्रत्यये स्वर्धे तूष्णीमि भुवः अन्वच्यानुलोम्ये शकदृशज्ञाग्ला घटरभ क्रमशः सहास्यार्थेषु तुमुन् पर्याप्तिवचनेष्वलमर्थेषु कर्तरिकृत् भव्यगेयप्रवचनीयोपस्थानीय जन्याप्लाव्यापात्या वा लक्कर्मणि च भावे च कर्मकेभ्यः तयोरेव कृत्यग्धकलब्धाः आदिकर्मणि कर्तरि च गत्यर्था कर्म कसृषशींस्तासव नरु हजीर्यतिभ्यश्च दाशगोघ्नौ सम्प्रदाने भेमादयोपादाने ताभ्य मन्त्रत्रोणादयः तोदिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः लस्य तिप्तस्जिसिप्तस्थमिभवसमस्ताथां तासाथां द्वं मिड्वहिमहिङ् टित आत्मनेपदानां टेरे तासस्ये लेटस्थजयोरे महोदय अलम् महोदय, अलम्। नमस्कारः। धन्यवादः, सम्यक् उक्तम्। नेक्स्ट् राघवेन्द्र महोदय। नमस्ते महोदय। नमस्कारः। लिटस्थजयोरे परस्मैपदानां नलतु स्थलतु सणल्वमाः विदोलटो वा पुनः परस्मैपदानां नलतु स्थलतु सणल्वमाः विदोलटो वा ब्रुवः पञ्चानामादित आहो ब्रुवः लोटो लङ्वत् एरुः सेर्यपिच्च वाच्छन्दसि मेर्निः आमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ लेटोडाटौ आत ऐ वैतोऽन्यत्र इतश्च लोपः परस्मैपदेषु स उत्तमस्य नित्यं इतः इतश्च थस्थस्थमिपां तान्तन्तामः लिङ्गस्सीयुट् यासुटु परस्मैपदेषु दात्तोङिच्च किदाशिषि झस्यरन् इटोत् सुट्टिथोः झेर्झुसु
सिजभ्यस्तविधिभ्यश्च आतः लङशाकटायनस्यैव द्विषश्च तिंशित्सार्वधातुकम् आर्धधातुकं शेषः लिट् लिङाशिषि छन्दस्युभयता धातु संबंधे समान अधिकरणे स्वांगे लिटस्थस्थस्थमिपां सप्तदश इति पाणिनीय सूत्रपाठे तृतीयाध्याये चतुर्थः पादः। उत्तमम्। नेक्स्ट श्यामला भगिनी। नमस्ते महोदय। नमस्कारः। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः धातुसम्बन्धे प्रत्ययाः क्रियासमभिहारे लोटो हिस्वौ वाच तद्वमोः समुच्चयेऽन्यान्तरस्याम् यथाविध्नुप्रयोग पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लिङ् लटः लुङ् लङ् लिटः लुङ् लङ् लिटः लुङ् लङ् लिटः लुङ् लङ् लिटः लिङ्गर्थे लोट् उपसंवादाशङ्कयोश्च तुमर्थे सेन असेन एकं तुमर्थे से सेन से सेन से कसेन तुमर्थे से सेन न से सेन से एकं क्षणं सेन भगिनि। Are you seeing the screen or are you reading from the book? No, screen only. तुमर्थे Then से you can सेन, read this right side. yeah. तुमर्थे से सेन असे. It is not nase. सेन असे. तुमर्थे से सेन न से सेन. एकं क्षणं भगिनि. If you are splitting it as sen, that is split in the sense if you are pausing it as sen, then it is ase, not nase. Okay. तुमर्थे से सेन असे असेन, or you have to tell together. Sen असे नसेन, sorry, सेन असे असेन से. तुमर्थे से सेन असे असेन से कसेन अद्यैन कद्यैन शद्यैन तवैन तवेनः प्रयै रोहिष्यै अव्यतिष्यै दशे प्लीज उपरि करोतु. तृषे विख्ये च शकिनमुल्कमुलौ ईश्वरे सुन्कसुनौ कृत्यार्थे तवैकेन्यत्वनः अवचक्षे च भावलक्षणे स्तेन कृण्वदिचरि हुतमिजनिभ्यस्तोसुन् स्रुपितृदो कसुन् अलङ्कल्वो प्रतिषेधयो प्राचां त्वा उदिचां मांगो व्यतिहारे उदिचां मांगो व्यतिहारे परावरयोगे च समानकर्तृकयोः
कर्तृकयोः पूर्वकाले आभीक्ष्ण्ये नमुल् च न यद्यनाकाङ्क्षे विभाषाङ्ग्रे प्रथम पूर्वेषु कर्मण्याक्रोशे कृं कमुनि स्वादुमि नमुल् अन्यथैवं कथमित्तुंसु सिद्धा प्रयोगश्चेत् यथा तथयोर्तोरसूया प्रतिवचने कर्मणि दृशिविदोः साकल्ये यावति विन्दजीवोः चर्मेदरयोः पूरेः वर्षप्रमाण ऊलोपश्चान्यतरस्यां चेले क्लोनोपेः निमूलसमूलयो कषः शुष्कचूर्णरूक्षेषु पिशः समूलाकृतजीवेषु हन्कृङ्ग्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः अधिकरणे बन्धः संज्ञायाम् अलं भगिनी धन्यवादः धन्यवादः नेक्स्ट कंदाल पद्मावती भगिनी अधिकरणे बन्धः संज्ञायां कर्त्रो जीव पुरुषयोर्नशिवहोः ऊर्ध्वेषु शिपूरोः उपमाने कर्मणि च कषादिषु यथा विद्यनुप्रयोगः उपदंशस्तृतीयायां हिंसार्थानां च समानकर्मकाणां सप्तम्यां चोपपीडरुधकर्षः समासक्तौ प्रमाणे च अपादाने परिप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विशिपतिपदि स्कन्दां व्याप्यमाना सेव्यमानयोः अस्य तितृषो क्रियान्तरे कालेषु नाम्यादिशि ग्रहोः अव्यये यथाभिप्रेताख्याने क्रियत्वाणमुलौ तिर्यच्चपवर्गे स्वाङ्गे तस्प्रत्यये कृभ्वोः नाथार्थप्रत्ययेष्व्यक्तेः तूष्णीमि भुवः भगिनी एकं क्षणं नादात् प्रत्यये च्व्यर्थे there is no visarga after that. नाथार्थप्रत्ययेष्वर्थे तूष्णीमि भुवः अवच्चानुलोम्ये स्वने शकदुषज्ञाग्लाघटरबलभक्रमसहार्हास्त्यर्थेषु तुमुन् पर्यप्तिवचनेष्वलमर्थेषु कर्तरि कृत् भव्यगेयप्रवचनीयोपस्थानीय जन्याप्लाव्यापात्या वा सम्यक् वा भव्यगेयप्रवचनीयोपस्थानीय जन्याप्लाव्यापात्या वा लः कर्मणि च भावे च कर्मकेभ्यः तयोरेव कृत्याक्तकलर्थाः आधिकर्मणि कर्तरि च गत्यर्थकर्मकश्लिषशींस्तास वसजनरुह जीर्यतिभ्यश्च दाशगोग्नौ सम्प्रदाने भीमादयोपादाने ताभ्यामन्यत्रोणादयः तोधिकरणे च द्रव्यगतिप्रत्यवसनात्
प्रत्यवसानार्थेभ्यः योधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः लस्य तिप्तस्जि सिप्तस्थमिब्बस्मस् तातां झ तासाथां द्व मिङ् वहि महिङ् एकं क्षणं पुनः तत्र एकं क्षणं ताताञ्च थासाथान्त्वम् इट् बहि महिङ् तातां झ थासाथां द्व मिग् वहि महिङ् मिड् डड डा वा सरि तातां झ तासाथां द्व मिड् वहि महिङ् मिड् वहि महिङ् सम्यक् न अन्ते ङकारः वा तत्र मिड् इत्यत्र टित आत्मने पदानां टेरे थासस्ये लिटस्ताजयोरे शिरे च परस्मै अलं पदानां भगिनि अलं धन्यवादः मुत्तुलक्ष्मी भगिनि लटस्तझयोरे शिरेच परस्मैपदानां नलतु सुस्थलतु स नल्वमाः विदो लटो वा भ्रुवः पञ्चानामादित आहो भ्रुवः लोटो लङ्वत् एरुः सेर्ह्यपिच्च वाच्छन्दसि मेर्निः आमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ लेटो डाटौ आत ऐ वैतोऽन्यत्र इतश्च लोपः परस्मैपदेषु स उत्तमस्य नित्यं नितः इतश्च तान्तन्तामः लिङ्गः सीयुट् यासुट् परस्मैपदेषु दात्तोङिच्च किदाशिषि झस्य रन् इटोत् सुट्तिथोः झेर्जुस् सिजभ्यस्तविधिभ्यश्च आतः लङशाकटायनस्यैव द्विषश्च तिङ्क्षित्सार्वधातुकम् आर्धधातुकं शेषः लिच्च लिङाशिषि छन्दस्युभयथा धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिटस्तस्थमिपां सप्तदश उत्तमं भगिनि अनुराधा भगिनि anyone else would like to chant kindly raise your hand नमस्कार आचार्य नमस्कारः इति पाणिनीय सूत्रपाठे तृतीयाध्याये चतुर्थः पादः धातु संबंधे प्रत्ययाः क्रियासमविहारे लोटो हिस्वौ वाच तद्धमोः समुच्चये नेत्तरस्यां यथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लङ् लिट् लिङ्गर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे से सेन से सेन से कसे न्यद्धै अध्यैन कद्धै कद्धैन शद्धै शद्धैन तवै तवैङ् तवेनः सम्यक् अस्ति वा आचार्य अत्र शङ्का अस्ति मम पुनः वदतु तुमर्थे से सेन से सेन से कसे कसे नद्धे अद्धैन कद्धे कद्धैन शद्धै शद्धेन तवे तवेङ् तवेनः एकं क्षणं सम्यक् उक्तं परं यत्र यत्र ऐ अस्ति तत् सम्यक् तत्र द्रष्टव्यं तुमर्थे से सेन से सेन् से कसेन अध्यैन् कध्यै कध्यैन् शध्यै ऐकारः सम्यक् एकत्र उच्यते इदानीं भवत्या अध्यै इत्यत्र नोक्तं परम् अध्यैन् इत्यत्र उक्तं तदनन्तरं कध्यै इत्यत्र उक्तं कध्यैन् इत्यत्र नोक्तम् एवं मध्ये मध्ये त्यक्त्वा उक्तवती
that breathing problem happens. I think I eat away when I feel low. Correct, correct. I know, but I can't do at times. Okay. Prayairohishyai avathishyai drishe vikhe cha drishe vikhe cha. Drashe or drishe? Drishe. दृशे विखे च शकीर्णमुल्कमुलौ ईश्वरे तो सुनकसुनौ कृत्यार्थे तवैकेन केन्यत्वनः अवचक्षे च भावलक्षणेस्तेऽन्न कृञ्वदीचरिहूतमि जनिभ्यस्तोऽसुन् सपितृदोः कसुन् अलङ्खल्वोः प्रतिषेधयो प्राचाङ्क्त्वा उदीचां माङ्गो व्यतिहारे परावरयोगे च अलं वा पठामि नैव भगिनि पठतु 40 समानकर्तृकयोः पूर्वकाले आभिक्ष्णे नमुल् च न यद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे क्रुयः खमुय्य स्वादुमी नमुल् अन्यथैव कथमित्थन्सु सिद्धा प्रयोगश्चेत् यथा तथयोरसूया प्रतिवचने कर्मणि दृशिविदोः साकल्ये यावती विन्दजीवोः चर्मोदरयोः पूरे वर्षप्रमाण ऊलोपाश्चास्यान्यतरस्यां चेलेक्नोपेः विमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु पिशः समूलाकृतजीवेषु ऋन्क्रियग्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः 40 जाता आचार्य अस्तु भगिनि सम्यक् धन्यवादाः भरणीश्वरी भगिनी नमस्ते मैम नमस्कारः नमस्ते अधिकरणे बन्धः संज्ञायां कर्त्रोर्जीवपुरुषयोर्नशिवहोः ऊर्ध्वे शुशिपुरोः उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायाम् अहिंसार्थानां च समानकर्मकाणां सप्तम्यां चोपपीठरुधकर्षः समासक्तौ प्रमाणे च द्वितीयायां च स्वाङ्गे ध्रुवो परिक्लिशयमाने च विशिपदि स्कन्धां व्याप्स्यमानसेव्यमानयोः स्कन्दां लोमः प्रण स्कन्धां व्याप्यमानसेव्यमानयोः अस्य त्रिशोः क्रियान्तरे कालेषु नाम्यादि शीघ्रहोः अव्यये यदा प्रेधाख्याने क्वि त्वा नमुलौ तिर्यच्य पवर्गे स्वाङ्गे तस्प्रत्यये कृभोः नाधातप्रत्यये श्वयर्ते तूष्णीं भूवः अन्वच्यानुलोम्ये शकदृशज्ञाला गटर
क्रमशःहर्षस्य अर्थेषु तुमुन् पर्याप्तिवचनेष्वलमर्थेषु कर्तरि कृत भव्यगेयप्रवचनीयोपस्थानीय जन्याप्लाव्यापात्या वा लः कर्मणि च भावे च कर्मेभ्यः तयोरेवे कृत्यक्तकलर्ताः आधिकर्मणि त्वा कर्तरि च गद्यार्थकर्म क्लिशक्षींस्तां सवसज नरुहजीर्यतिभ्यक्ष दशागोग्नौ सम्प्रदाने दाशगोघ्नौ सम्प्रदाने भीमधयोपाधाने ताभ्यामन्त्यत्रणोदयः तोधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः लस्य तिप्तस्तातां च तासातां त्वमिडवहि महिं टित् आत्मनेपदानां तेरे तासस्ये लिडस्तज्योरेशिरेच परस्मैपदानां नलतु धन्यवादाः अखिला शेषाद्रि भगिनी नमस्ते महोदय। नमस्काराः। लिटस्तझयोरे शिरे च परस्मैपदानान्नलतुसु स्थलथुसडल्वमाः विदो लटो वा भृगः पञ्चानामादित आहो भृगः लोटो लङ्वत् येरुः सेह्यपिच्च वाच्छन्दसि मेर्निः आमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ लेटोडाटौ आत ऐ वैतोऽन्यत्र इतश्च लोपः परस्मैपदेषु स उत्तमस्य नित्यं इतः इतश्च तस्थस्थमिपान्तान्तन्तामः एकं भगिनि तत्र तस्थस्थमिपं त इति प्रथमतकारे महाप्राणः नास्ति तस्थस्थमिपान्तान्तन्तामः तस्थस्थमिपान्तान्तन्तामः लिङ्गस्फीयुट् यासुट् परस्मैपदेषु दात्तोङिच्च किदाशिषि झस्य रन् इटोत् सुट्तिथोः झेर्जुस सिजभ्यस्त विधिभ्यश्च आतः लङशाकटायनस्यैव द्विषश्च तिंशित् सार्वधातुकम् आर्धधातुकं शेषः लिट् च लिङाशिषि छन्दस्युभयथा धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिटस्तस्थमिपान् सप्तदश इति पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः। धन्यवादः महोदय। धन्यवादाः। Okay, there are still 3 people, I guess. So we'll tell 20 sutras. Lanka Surya Bhagini from 61 onwards. Yes. रियच्छपवर्गे स्वाङ्गे तस्पृच्छये कृभ्योः नाधार्थप्रच्छये वर्गे तूष्णीमि भुवः अन्वच्छानुलोम्ने
शकदृशज्ञाग्लाघटप्रभ लभक्रम सह समारोह सह क्रमसहर्ष सहार्ष सहार्हस्ति अर्थेषु तुमन् पर्याप्तिवचनेषु लम् अर्थेषु कत्तरीकृत भव्यगेय प्रवचनेयोपस्थानेय जन्याप्लाव्य आपाथ्या वा लकर्मणि च भावे च अकर्मकेभ्यः तयो एव कृच्यर्थखलर्थे आदिकर्मणि तत्कर्तरिच्छ गच्छद्धकर्मकश्लेषशींस्ता आस्वसजनरुह दाशगोघ्नौ संप्रदाने भेमादय अपादाने ताभ्याम् अन्यत्रोनादयः तः अधिकरणे च द्रव्यगतिप्रत्यवसानाद्धेभ्यः लस्य तिप्तश्चिसिप्तस्थ सिप्पस्मस्त आतां झथासाभ्यां ध्वं इड्वहि महिंग टित आत्मनेपदानां टेरे थासस्थे लिटस्थर्जयो रेषि रेच्छ ಧನ್ಯವಾದ. धन्यवादः. अपराजिता भगिनी. लिटस्तझयोरेषिरेच् परस्मैपदानां नलतु सुस्थलधुसनमल्वमाः विदोलटो वा ब्रुवः पञ्चानामादित आहो ब्रुवः लोटो लङ्वत् एरुः सेर्ह्यपिच्च वाच्छन्दसि मेर्निः अमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ लेटोडाटौ आत ऐ वैतोऽन्यत्र इतश्च लोपः परस्मैपदेषु स उत्तमस्य नित्यं इतः इतश्च. ಧನ್ಯವಾದ. ಸುಬ್ಬಲಕ್ಷ್ಮಿ ಭಗಿನಿ. ನಮಸ್ಕಾರः ಆಚಾರ್ಯ. ನಮಸ್ಕಾರः. तस्थस्थमिपान्तान्तं तामः लिङ्गस्सीयुट् यासुट्परस्मैपदेषु दात्तो निच्च किदासिषि झस्यरन् इटोत् सुट्तिथोः झेर्जुस् सिजभ्यस्तविधिभ्यश्च आतः लङ्गः शाकटायनस्यैव द्विषश्च तिंशित् सार्वधातुकम् आर्धधातुकं शेषः लिट् च लिङ्गाशिषि छन्दस्युभयथा धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिट्स् तस्थस्थमिपां सप्तदश इति पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः. उत्तमम्. सर्वेभ्यः धन्यवादाः. We learned today's class. येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. लोकाः समस्ताः सुखिनो भवन्तु.